मम प्रियाः देशवासिनः नमस्कारः। अद्य वयं मन की बात प्रसारणस्य 96तमे अंके युक्ताः स्मः। मन की बात कार्यक्रमस्य अग्रिमाङ्कः 23-द्विसहस्रतमवर्षस्य प्रथमः अंकः भविष्यति। भवद्भिः ये सन्देशाः प्रेषिताः तेषु गच्छतः 22-द्विसहस्रतमवर्षस्य विषये चर्चयितुं महान् आग्रहः कृतः। अतीतस्य अवलोकनं तु सर्वदा अस्मभ्यं वर्तमान भविष्ययोः सज्जतायै प्रेरयति। 22-द्विसहस्रतमे वर्षे देशस्य लोकानां सामर्थ्यं, तेषां सहयोगः, तेषां संकल्पः, तेषां च सफलतानां विस्तरः एतावद् अधिकम् अस्ति यत् मन की बात कार्यक्रमे सर्वस्य समावेशः कठिनः भवेत्। 22-द्विसहस्रतमः वर्षः सत्यमेव विविधदृशा अत्यन्तं प्रेरकः, अद्भुतः च अवर्तत। एतस्मिन् वर्षे भारतेन स्वतन्त्रतायाः 75 वर्षाणि पूरितानि। एतस्मिन् वर्षे अमृतकालस्य प्रारम्भः जातः। एतस्मिन् वर्षे देशेन नूतना गतिः अवाप्ता। सर्वैः देशवासिभिः उत्तरोत्तरम् उत्तमकार्याणि कृतानि। 22-द्विसहस्रतमवर्षस्य विभिन्न सफलताभिः अद्य सम्पूर्णे विश्वे भारताय किञ्चन विशिष्टं स्थानं निर्मितम् अस्ति। 22-द्विसहस्रतमवर्षः अर्थात् भारतद्वारा विश्वस्य पञ्चम बृहत्तम अर्थव्यवस्थात्वेन प्राप्तिः। 22-द्विसहस्रतमवर्षः अर्थात् भारतद्वारा 20-200 कोटि सूच्यौषधस्य अविश्वसनीयं मानाङ्कनम्। 22-द्विसहस्रतमवर्षः अर्थात् भारतद्वारा निर्यातस्य $400 बिलियन मितात्मकस्य मानाङ्कस्य अतिक्रान्तिः। 22-द्विसहस्रतमवर्षः अर्थात् देशस्य प्रत्येकं जनद्वारा आत्मनिर्भर भारतस्य संकल्प स्वीकारः। न केवलं स्वीकारः अपितु क्रियान्वयनम् एव। 22-द्विसहस्रतमवर्षः अर्थात् भारतस्य प्रथमस्य स्वदेश निर्मितस्य विमानवाहकपोतस्य INS विक्रान्तस्य स्वागतम्। 22-द्विसहस्रतमवर्षः अर्थात् अंतरिक्षक्षेत्रे, नभोयन्त्रक्षेत्रे, प्रतिरक्षाक्षेत्रे च भारतस्य कीर्तिमानम्। 22-द्विसहस्रतमवर्षः अर्थात् प्रत्येकस्मिन् क्षेत्रे भारतस्य सामर्थ्यमिति। क्रीडाक्षेत्रेऽपि भवन्तु नाम राष्ट्रमण्डलीय क्रीडाः वा अस्माकं महिला हॉकी वृन्दस्य विजयः, अस्मदीयैः युवजनैः प्रबलं सामर्थ्यं प्रदर्शितमस्ति। सखायः उक्तेन एतेन सर्वेण सह 22-द्विसहस्रतमवर्षः इतोपि केनचित् कारणेन सर्वदेव स्मृतः भविष्यति। एतच्च अस्ति एक भारतं श्रेष्ठ भारतम् इत्यस्याः भावनायाः विस्तरः। देशस्य जनैः ऐक्यभावम् आमानयितुमपि अनेकानि अद्भुता योजनानि कृतानि। गुजरातस्य माधवपुरमेलकं स्यात् यत्र रुक्मिणी विवाहः अथ च भगवतः कृष्णस्य पूर्वोत्तर सम्बन्धाः आमान्यन्ते, भवतु नाम तत्काशी तमिल संगमम्। एतेषु पर्वसु अपि एकतायाः अनेके वर्णाः दृष्टाः। 22-द्विसहस्रतमे वर्षे देशवासिभिः इतोपि कश्चन अमरेतिहासः लिखितः। ऑगस्ट मासे प्रवृत्तं हर घर तिरंगा इत्याख्यम् अभियानं कः खलु विस्मर्तुं शक्नोति। ते क्षणाः यदा प्रत्येकं देशवासिषु रोमाञ्चः सञ्जायते स्म। स्वतन्त्रतायाः 75 वर्षाणाम् एतस्मिन् अभियाने समग्रोऽपि देशः त्रिरङ्गमयः जातः। 6 कोटितः अपि अधिकाः लोकाः त्रिरङ्गध्वजैः सह स्वीय सेल्फी चित्राणि प्रेषितवन्तः। स्वतन्त्रतायाः एषः अमृतमहोत्सवः इदानीम् आगामिनि वर्षे अपि एतत् प्रकारेण एव चलिष्यति। अमृतकालस्य मूलम् इतोपि दृढं करिष्यति। सखायः अस्मिन् वर्षे भारतेन G20 समूहस्य अध्यक्षतायाः दायित्वमपि अवाप्तम्।
अहं गतवारम् एतस्मिन् सविस्तरं चर्चितवान् आसम्। 23-द्विसहस्रतमे वर्षे अस्माभिः G20 समूहाय उत्साहः इतोपि ऊर्ध्वं नेतव्यः। एतच्च आयोजनं किञ्चन सफलं जनान्दोलनं करणीयमिति। मम प्रियाः देशवासिनः, अद्य विश्वे क्रिसमस पर्व अपि महदुत्साहेन आचर्यते। एतत् जीसस् क्राइस्ट इत्यस्य जीवनं, तदीयानां शिक्षाणां स्मरणस्य दिनम् अस्ति। अहं भवतः सर्वान् क्रिसमस पर्वणः अनन्ताः शुभकामनाः कथयामि। सखायः, अद्य अस्माकं सर्वेषामपि श्रद्धेयस्य अटल बिहारी वाजपेयी वर्यस्य जन्मदिनम् अपि अस्ति। स महान् राजनेता अवर्तत, येन देशस्य असाधारणं नेतृत्वं कृतम्। प्रत्येकं तस्य कृते किञ्चन विशिष्टं स्थानम् अस्ति। कोलकातातः आस्था महोदयायाः एकं पत्रम् अहं प्राप्तवान्। एतस्मिन् पत्रे तया अनतिचिरं कृतायाः दिल्ली यात्रायाः उल्लेखः कृतः। सा लिखति यदेतस्मिन् अवधौ प्रधानमन्त्री संग्रहालयं द्रष्टुं सा समयं कल्पितवती। एतस्मिन् संग्रहालये तस्यै अटलवर्यस्य निदर्शिका अत्यन्तम् अरोचत। अटलवर्येण सह आकृष्टं चित्रं तु तस्यै चिरस्मृतिस्वरूपम् अजायत। अटलवर्यस्य निदर्शिन्यां वयं देशाय कृतस्य तदीयस्य बहुमूल्ययोगदानस्य दर्शनं कर्तुं शक्नुमः। आधारभूत संरचना भवतु, शिक्षा भवतु उत विदेशनीतिः, तेन भारतं प्रत्येकस्मिन् क्षेत्रे नूतन शिखरं यावत् नीतम्। अहम् एकवारं पुनः अटलवर्यं हृदयेन अभिनन्दामि। सखायः, श्वः डिसेम्बर मासस्य 26 दिने वीरबालक दिवसः अस्ति। अथ एतस्मिन् अवसरे दिल्ल्यां साहिबजादा जोरावर सिंह वर्यस्य, साहिबजादा फतेह सिंह वर्यस्य च स्मृतौ समर्पिते कार्यक्रमे सहभागितायै सौभाग्यं प्राप्तवान्। देशः साहिबजादा इत्यनयोः अथ च मातुः गुजरी इत्यस्याः बलिदानं सर्वदा स्मरिष्यति। मम प्रियाः देशवासिनः, अस्माकं संस्कृतौ कथ्यते यत् सत्यं किं प्रमाणं, प्रत्यक्षं किं प्रमाणम्, अर्थात् सत्याय प्रमाणस्य आवश्यकता नैव भवति। यत् प्रत्यक्षम् अस्ति तस्मै अपि प्रमाणस्य आवश्यकता न भवति। परं विषयः यदा आधुनिकस्य चिकित्सा विज्ञानस्य भवति, तर्हि तत्र सर्वथा महत्वपूर्णं भवति प्रमाणम्, अर्थात् साक्ष्यम्। आबहोः कालात् भारतीय जीवनस्य अंगभूतेषु योगायुर्वेद सदृशेषु अस्माकं शास्त्रेषु साक्षाधारित शोधस्य न्यूनता सर्वदा समाह्वान रूपा अवर्तत। परिणामाः दृश्यन्ते, परं प्रमाणानि न भवन्ति। परम् अहं प्रसन्नः अस्मि यत् साक्षाधारिते औषधियुगे अधुना योगः, आयुर्वेदः च आधुनिकयुगस्य निरीक्षणे निकषे च साफल्यम् अधिगच्छन्ति। भवन्तः सर्वे मुम्बईस्थस्य टाटा मेमोरियल केन्द्रस्य विषये अवश्यं श्रुतवन्तः स्युः। एतेन संस्थानेन शोधक्षेत्रे नवाचारार्थम् अथ कर्करोग चिकित्सायां प्रभूतं नाम अर्जितम् अस्ति। एतेन केन्द्रेण कृतः गभीरशोधः समक्षम् आगतः, यः खलु स्तनकर्करोगिभ्यः योगः अत्यन्तं प्रभावशाली अस्ति। टाटा मेमोरियल केन्द्रेण स्वकीयाः शोधपरिणामाः अमेरिका देशे विहिते प्रतिष्ठिते ब्रेस्ट कैंसर विषयके सम्मेलने प्रस्तुताः। एतैः परिणामैः विश्वस्य महतां विशेषज्ञानां ध्यानम् आकृष्टम् अस्ति। यतः टाटा मेमोरियल केन्द्रेण साक्षाधारेण उपस्थापितं यत् कथं रोगिणः योगेन लाभान्विताः जाताः। एतस्य केन्द्रस्य शोधानुसारेण नियतेन योगाभ्यासेन स्तनकर्करोगिणां स्वास्थ्यलाभस्य अथ च मृत्युसंकटे प्रतिशतं 15% क्षयः अनुभूतः अस्ति। भारतीय पारंपरिक चिकित्सायाम् एतत् प्रथमम् उदाहरणम् अस्ति यत् पश्चिमपद्धत्या निर्मितमानकेषु परीक्षितमस्ति। सहैव एतत् प्रथमम् अध्ययनम् अस्ति यस्मिन् स्तनकर्करोगेण प्रभावितासु महिलासु योगेन उत्तम जीवनाय कश्चन मार्गः परिलक्षितः अस्ति। एतेन दीर्घकालिकलाभाः अपि समक्षम् आगताः।
टाटा मेमोरियल केन्द्रेण स्वीयाः अध्ययन परिणामाः पेरिस नगरे प्रवृत्ते यूरोपियन सोसाइटी ऑफ मेडिकल ऑन्कोलॉजी इत्यस्मिन् सम्मेलने प्रस्तुताः। सखायः अद्यतने युगे भारतीय चिकित्सा पद्धतयः यावदधिकं साक्षाधारिताः भविष्यन्ति तावत् एव सम्पूर्णे विश्वे तदीय स्वीकार्यता वर्धिष्यते। एतद् एव विचिन्त्य दिल्ल्याः एम्स चिकित्सालये अपि कश्चन प्रयासः क्रियमाणः वर्तते। अत्र अस्माकं पारम्परिक चिकित्सा पद्धतयः सत्यापिताः कर्तुं 6 वर्षपूर्वं सेंटर फॉर इंटीग्रेटिव मेडिसिन एंड रिसर्च इत्याख्यस्य केन्द्रस्य स्थापना कृता आसीत्। एतस्मिन् अत्याधुनिक प्रविधीनां शोधप्रकाराणां च उपयोगः क्रियते। एतत् केन्द्रं पूर्वमेव प्रतिष्ठितेषु आन्ताराष्ट्रिय शोधपत्रिकासु 20 शोधपत्राणि प्रकाशितवत्। अमेरिकन कॉलेज ऑफ कार्डियोलॉजी इति पत्रिकायां प्रकाशिते एकस्मिन् शोधपत्रे सिंकपी रोगग्रस्तेभ्यः योगेन जायमानाः लाभाः उद्धृताः सन्ति। एतेन प्रकारेण न्यूरोलॉजी जर्नल इत्युक्ते स्नायुविज्ञान सम्बद्धे माइग्रेन इति विषयके च शोधपत्रे योगस्य लाभाः उक्ताः सन्ति। एतद् अतिरिच्य अन्येषु रोगेषु अपि योगस्य लाभविषयकम् अध्ययनं प्रवर्तते। यथा हृदय रोग विषये, अवसाद विषये, निद्रा विकार विषये अथ च गर्भावस्थायां महिलाभ्यः संभावित समस्यानां विषये च। सखायाः कतिपय दिनानि पूर्वम् एव अहं विश्व आयुर्वेद सम्मेलनाय गोवा राज्ये आसम्। एतस्मिन् 40 देशेभ्यः प्रतिभागिनः उपस्थिताः आसन्। अत्रैव 550 वैज्ञानिक शोधपत्राणि प्रस्तुतानि। भारतं समेत्य विश्वस्य प्रायः 200 समवायैः प्रदर्शिन्यां स्वीयोत्पादाः प्रदर्शिताः। 4 दिवसात्मके एतस्मिन् आयोजने लक्षाधिकाः जनाः आयुर्वेद सम्बद्धान् स्वानुभवान् आनन्दपूर्वकं जीवितवन्तः। आयुर्वेद सम्मेलने अपि अहं विश्वतः आगतानाम् आयुर्वेद विशेषज्ञानां समक्षं साक्षाधारित शोधार्थम् आग्रहं पुनः निवेदितवान्। येन प्रकारेण कोरोना वैश्विक महामारी समये योगायुर्वेदयोः शक्तिं वयं सर्वे पश्यन्तः स्मः, तस्मिन् योग सम्बद्धः साक्षाधारित शोधः अत्यन्तं महत्वपूर्णं भविष्यति। मम एषः आग्रहः भवतः सर्वान् प्रति अपि अस्ति यत् योगेन आयुर्वेदेन च अस्माकीनया पारंपरिक चिकित्सा पद्धत्या सम्बद्धस्य एतादृश प्रयासस्य कापि सूचना भवति तर्हि तां सूचनां सामाजिक संचार माध्यमेषु अवश्यं भवन्तः स्थापयन्तु। मम प्रियाः देशवासिनः, विगतैः कतिपयेषु वर्षेषु वयं स्वास्थ्य क्षेत्रेण सम्बद्धेषु महत्समाह्वानेषु विजयं प्राप्तवन्तः। एतस्य पूर्णः श्रेयः अस्माकं चिकित्साविज्ञेभ्यः, वैज्ञानिकेभ्यः, देशवासिनाम् इच्छाशक्तिः च गच्छति। वयं भारततः स्मॉल पॉक्स, पोलियो अथ च गिनिया वॉर्म प्रभृति रोगान् समाप्तान् कृतवन्तः। अद्य मन की बात इत्यस्य श्रोतॄन् अहम् एकस्य समाह्वानविषये सूचयितुम् इच्छामि यत् अधुना समाप्तप्रायः अस्ति। एतत् समाह्वानम् एषः रोगः अस्ति कालाजार इति। एषः रोगः परजीविनः सैंड फ्लाई अर्थात् शुक्तिमक्षिकायाः दंशेन प्रसरति। यदा कश्चन कालाजार रोगग्रस्तः भवति तदा सः मासान् यावत् ज्वरग्रस्तः भवति। रक्तस्य अभावः, दुर्बलता च जायते, शरीरं निर्बलं भवति, शरीरभारः च अपक्षीयते। एषः रोगः आबालवृद्धेषु यस्मै कस्मै वा भवितुम् अर्हति, परं सर्वेषां प्रयासैः कालाजार नामधेयः अयं रोगः अधुना तीव्रगत्या समाप्तिं गच्छति। कतिपयकालपूर्वं कालाजार रोगस्य प्रकोपः 4 राज्यानां 50 जनपदेषु प्रसृतः आसीत्, परम् अधुना एषः रोगः बिहार झारखण्डयोः 4 जनपदान् यावत् अवशिष्टः।
अहम विश्वसिमि यद् बिहार झारखण्डयोः लोकानां सामर्थ्यं तेषां जागरूकता एतेभ्यः चतुर्भ्यः जनपदेभ्यः अपि कालाजार रोगं समाप्तं कर्तुं प्रशासनेन क्रियमाणानां प्रयासानां सहायतां करिष्यति। कालाजार प्रभावित क्षेत्रस्य लोकान् प्रति अपि मम आग्रहः अस्ति ते द्वयोः विषययोः अवश्यम् अवधानं कुर्वन्तु। एकमस्ति सैन्फ्लाई उत शुक्तिमक्षिकासु नियन्त्रणं, द्वितीयं च शीघ्रातिशीघ्रम् एनं रोगम् अभिज्ञाय एतस्य पूर्णचिकित्सा। कालाजार रोगस्य चिकित्सा सरला अस्ति। एतस्मै प्रयुक्ताः औषधयः अपि अत्यन्तम् उत्तमाः। केवलं भवद्भिः सतर्कैः भाव्यम्। ज्वरः भवति तर्हि सहजतया न स्वीकरणीयम्। अथ च शक्तिमक्षिकाणां समाप्तये औषधिप्रयोगः सततं करणीयः। विचारयन्तु, अस्माकं देशः यदि कालाजार रोगादपि मुक्तः भविष्यति तर्हि एतत् अस्मभ्यं कियतः हर्षस्य विषयः भविष्यति। सर्वेषाम् अनया प्रयासभावनया एव वयं भारतं 25,200 वर्षपर्यन्तं क्षयरोगमुक्तं कर्तुमपि एतत् कार्यं कुर्वन्तः स्मः। भवन्तः दृष्टवन्तः स्युः विगतेषु दिनेषु यदा क्षयरोगमुक्त भारताभियानम् आरब्धं तदा सहस्रशः जनाः क्षयरोगग्रस्तानां सहायतायै अग्रे आगताः। एते जनाः निक्षयमित्रं भूत्वा क्षयरोगिणां सेवां कुर्वन्तः सन्ति। तेषाम् आर्थिक सहयोगं कुर्वन्तः सन्ति। जनसेवायाः जनसहभागितायाः एषा एव शक्तिः प्रत्येकं कठिनलक्ष्यं प्राप्तं कारयति एव। मम प्रियाः देशवासिनः, अस्माकं परम्परायाः संस्कृते च मात्रा गङ्गया सह अविच्छिन्न सम्बन्धः अस्ति। गङ्गाजलम् अस्माकं जीवनधारायाः अभिन्नम् अङ्गं वर्तते। अस्माकं शास्त्रेषु अपि उक्तं, नमामि गङ्गे तव पादपङ्कजं सुरासुरैः वन्दित दिव्यरूपम् भुक्तिं च मुक्तिं च ददासि नित्यं भावानुसारेण सदा नराणाम्। अर्थात हे माता गंगे, भवती स्वभक्तेभ्यः तदीय भावानुरूपं सांसारिक सुखम आनंदम मोक्षम च प्रददाति। सर्वे भवत्याः पवित्र चरणयोः वन्दनं कुर्वन्ति। अहमपि भवत्याः पवित्रयोः चरणयोः स्वीयं प्रणामम् अर्पयामि। एतस्याम् अवस्थायां सहस्रवर्षेभ्यः प्रवाहेन वहन्तीं गङ्गामातरं स्वच्छस्थापनं नः महत्तमं दायित्वमस्ति। एतेन उद्देश्येन 8 वर्षपूर्वम् अस्माभिः नमामि गङ्गे इत्यस्य अभियानस्य आरम्भः कृतः आसीत्। अस्मभ्यं सर्वेभ्यः अयं हि गौरवविषयः यत् भारतस्य एषः पदक्षेपः अद्य विश्वस्य वर्धापनं प्राप्नोति। संयुक्तराष्ट्रेण नमामि गंगे अभियानं पारिस्थितिकी तंत्रस्य पुनः स्थापनायै प्रवर्तमानेषु विश्वस्य उत्कृष्टेषु 10 पदक्षेपेषु युक्तमस्ति। एषा इतोपि काचित् प्रसन्नता अस्ति यत् विश्वस्य 6,100 एतादृशेषु पदक्षेपेषु नमामि गंगे इत्यनेन प्रकल्पेन अयं सम्मानः प्राप्तः अस्ति। सखायः नमामि गंगे अभियानस्य सर्वतः महती ऊर्जा जनानां सतत सहभागिता अस्ति। नमामि गंगे अभियाने गंगा प्रहरीणाम् अथ च गंगादूतानां महती भूमिका अस्ति। ते वृक्षारोपणेन, घट्टस्वच्छतया, गंगायाः आरार्तिक्येन, वीथिनाटकैः, चित्रकलया अथ कविताभिः च जागरूकतायै निरताः स्मः। एतेन अभियानेन जैव विविधतायामपि परिष्कारः दृष्टियोग्यः अस्ति। हिल्सा, मत्स्य, गंगा डॉल्फिन, कच्छपानां विभिन्न प्रजातीनां संख्यायाम् अतिवृद्धि जाता। गंगायाः पारिस्थितिकी तंत्रं स्वच्छं जातं, तस्मात् आजीविकायै अन्ये अवसराः अपि संवर्धिताः सन्ति। अत्र अहं जलज आजीविका मॉडल इत्यस्य चर्चां कर्तुम् इच्छामि यत् जैव विविधतां निध्याय एव सज्जीकृतम्। एषः पर्यटनाधारितः नौकाविहारः 26 स्थानेषु आरब्धः अस्ति। स्पष्टमस्ति नमामि गंगे लक्ष्यस्य विस्तारः तस्य क्षेत्रं नद्याः स्वच्छतायाः अपेक्षया अधिकम् एव अस्ति।
एकतः यत्र एतत् अस्माकम् इच्छाशक्ते अथक प्रयासानां प्रत्यक्ष प्रमाणमस्ति, तत्रैव अपरतः एतत् पर्यावरण संरक्षण दिशि विश्वाय नूतनं पथ प्रदर्शनमपि अस्ति। मम प्रियाः देशवासिनः, यदि अस्माकं संकल्पशक्तिः दृढा भवेत् तर्हि महत् समाह्वानानि अपि सरलानि जायन्ते। एतस्य दृष्टान्तः प्रस्तुतः अस्ति सिक्किम राज्यस्य थेगु ग्रामस्य सांगे शेर्पा वर्येण। एषः विगतेभ्यः 14 वर्षेभ्यः 12,000 फीटतः अधिके उन्नते स्थाने पर्यावरण संरक्षणाय कार्यरतः अस्ति। सांगे वर्यः सांस्कृतिकं पौराणिक महत्वयुतं छांगु सरोवरं स्वच्छं स्थापयितुं सत्सङ्कल्पः कृतः अस्ति। स्वीयैः अथक प्रयासैः सह एतस्य ग्लेशियर सरोवरस्य स्वरूपम् एव परिवर्तितवान्। 2008 वर्षे सांगे शेर्पा वर्यः यदा स्वच्छताया एतदभियानम् आरभत तदा सः बहुविधं काठिन्यम् अन्वभवत्। परं कतिपये एव समये एतस्मिन् पावनकर्मणि युवभिः, ग्रामीणैः, पञ्चायत सभया च प्रभूतः सहयोगः आरब्धः। अद्य यदि भवन्तः छांगु सरोवरं द्रष्टुं गमिष्यन्ति तर्हि तत्र सर्वस्थलेषु बृहदाकारकाः अवकरकण्डोलाः मेलिष्यन्ति। अधुना अत्र एकत्रितः अवकरः पुनः निर्मितये प्रेष्यते। अत्र आगतेभ्यः पर्यटकेभ्यः वस्त्रनिर्मिताः अवकरस्यूताः अपि दीयन्ते, येन ते अवकरान् कुत्रापि न क्षिपेयुः। अधुना अत्यन्तं स्वच्छं जातम् एतं सरोवरं द्रष्टुं प्रत्येकं वर्षे प्रायः 5 लाख पर्यटकाः अत्र प्राप्नुवन्ति। छांगु सरोवरस्य संरक्षणस्य तस्मै उत्तमप्रयासाय सांगे शेर्पा महोदयः अनेकाभिः संस्थाभिः सम्मानितः अपि जातः। एतादृशप्रयासानां कारणेन एव अद्य खलु सिक्किम राज्यस्य गणना भारतस्य सर्वतः स्वच्छ राज्येषु भवति। अहं सांगे शेर्पा वर्यस्य तदीय सहयोगिनां सहैव च देशे पर्यावरण संरक्षणार्थं प्रयासरतानां सर्वेषां जनानां हृदयेन प्रशंसां करोमि। सखायः, मम प्रसन्नता अस्ति यत् स्वच्छ भारत मिशन इति लक्ष्यम् अधुना प्रत्येकं भारतीयस्य मनसि दृढं जातम्। 14 वर्षे एतस्य जनान्दोलनस्य आरम्भकाले एव एतत् शिखरं यावत् नेतुं लोकैः विरलाः प्रयासाः कृताः। अथ च एते प्रयासाः केवलं समाजस्तरे नैव अपितु सर्वकारपरतया अपि प्रवर्तन्ते। सततम् एतेषां विहितप्रयासानां परिणामः एषः यत् अवकरस्य निष्कासनेन, अनावश्यक वस्तूनां निष्कासनेन कार्यालयेषु प्रभूतं स्थानम् उपयोगाय रिक्तं भवति, नूतनं स्थानं प्राप्यते। पूर्वं स्थानाभावे कार्यालयाः दूरं दूरं भाटकेन स्वीकरणीयाः भवन्ति स्म। एतेषु दिनेषु स्वच्छता कारणेन एतावत् स्थानं प्राप्यते यत् एकस्मिन्नेव स्थाने सर्वकार्यालयाः सन्ति। गतदिनेषु सूचना प्रसारण मंत्रालयेन अपि मुम्बय्याम्, अहमदाबादे, कोलकातायां, शिलोंगे, अन्य नगरेषु अपि च कृतः। अथ तेन च कारणेन अद्य तेभ्यः कुत्रचित् तलद्वयं, कुत्रचित् तलत्रयं च पूर्णतः नूतनतया उपयोगाय प्राप्ताः सन्ति। आत्मनः स्वच्छता कारणेन अस्माकं संसाधनानां यथेष्ट प्रयोगस्य उत्तमः अनुभवः जायते। समाजे, ग्रामे ग्रामे, नगरे नगरे तथैव च कार्यालयेषु अपि एतत् अभियानं देशाय सर्वथा उपयोगी सिद्ध्यति। मम प्रियाः देशवासिनः, अस्माकं देशे स्वकला संस्कृतिम् अवलम्ब्य काचित् नूतना जागरूकता आयाति, नवचेतना जागृता भवति। मन की बात कार्यक्रमे वयं प्रायः एतादृशानाम् उदाहरणानां चर्चामपि कुर्मः। यथा कला, साहित्यं, संस्कृतिः च समाजस्य सामूहिक न्यासः भवति, तथैव एतम् अग्रे वर्धापनस्य दायित्वमपि सम्पूर्ण समाजस्य भवति। एतादृशः एव कश्चन सफलप्रयासः लक्षद्वीपे प्रवर्तते। अत्र कल्पेनी द्वीपे एकः वृन्दः अस्ति, कुमेल ब्रदर्स चैलेंजर्स क्लब इति। एषः वृन्दः युवजनान् स्थानीयसंस्कृत्यै पारम्परिक कला संरक्षणाय च प्रेरयति। अत्र युवभ्यः स्थानीयानां कोल्कली, परिचाकली, किलिप्पाट्ट कलानां पारम्परिक गीतानां च प्रशिक्षणं दीयते। अर्थात् पुरातनन्यासः नवसन्ततीनां हस्तेषु सुरक्षितः जायते, वर्धमानः च अस्ति। सखायः, अहं प्रसन्नः अस्मि यत् एतत् प्रकारकाः प्रयासाः न केवलं देशे
अपि तु विदेशे अपि प्रवर्तन्ते। अनतिचिरम् एव दुबईतः सूचना प्राप्ता अस्ति यत् तत्रत्येन कलरी क्लब इत्यनेन विश्वमानाङ्कस्य गिनीस् पुस्तके स्वनाम अंकितं कारितम्। भवत्सु कश्चन अपि एतत् चिन्तयन् स्यात् यत् दुबई स्थितेन वृन्देन कीर्तिमानं स्थापितं तर्हि अनेन भारतस्य कः सम्बन्धः? वस्तुतः एतत् मानाङ्कनं भारतस्य प्राचीनया मार्शल आर्ट इति कलरीय पट्टुकलया सम्बद्धः अस्ति। एतत् कीर्तिमानं सहैव सर्वाधिकजनैः कलरी प्रदर्श निर्मितम् अस्ति। दुबई स्थितेन कलरी क्लब इत्यनेन दुबई आरक्षि बलेन सह मिलित्वा एतत् परिकल्पितम्, अथ च संयुक्त अरब अमीरातस्य राष्ट्रिय दिने प्रदर्शितम्। एतस्मिन् आयोजने 14 वर्षीय बालात् आरभ्य 60 वर्षदेशीयैः जनैः स्वीयायाः कलरी क्षमतायाः उत्कृष्टं प्रदर्शनं कृतम्। विभिन्नाः सन्ततयः कथम् एकां प्राचीन परम्परां संवर्धयन्तः पूर्णमनोयोगेन प्रसारं कुर्वन्ति एतत् हि तस्य किञ्चन अद्भुतम् उदाहरणं वर्तते। सखायः मन की बात इत्यस्य कर्णाटकस्थस्य गडक जनपदस्य श्रोतुः क्वेमश्री विषये वक्तुमिच्छामि। क्वेमश्रीः दाक्षिणात्यां कर्णाटक कला संस्कृतिं पुनरुज्जीवयितुं गतेभ्यः 25 वर्षेभ्यः सततं संलग्नः वर्तते। भवन्तः कल्पनां कर्तुं शक्नुवन्ति यत् तदीयं तपः कियत् महत् वर्तते। पूर्वं तु होटल इति भोजनावासालय प्रबंधन व्यवसायेन तदीया संबद्धता आसीत्, परन्तु स्वीय संस्कृत्या परम्परया च सह एतावती आसक्ति आसीत् यत् एतत् पुनरुज्जीवन कार्यमेव तदीयं लक्ष्यं सञ्जातम्। कलाचेतना इति नाम्ना कश्चन मञ्चः विनिर्मितः। अद्यत्वे अयं मञ्चः कर्णाटकस्थानां देशीयानां वैदेशिकानां च कलाकाराणां नैकान् कार्यक्रमान् आयोजयति। अस्मिन् स्थानीय कलां संस्कृतिं च संवर्धयितुम् अनेके नवाचाराः विधीयन्ते। सखायः स्वीयां कलां संस्कृतिं च प्रति देशवासिनाम् अयम् उत्साहः स्वीय परम्परा विषयक गर्वस्यैव प्रकटीकरणं वर्तते। अस्माकं देशे तु प्रत्येकस्मिन् कोणे एतादृश्यः एव अनेकाः परम्पराः आत्मसात् कृताः सन्ति। अस्माभिरपि ताः सज्जीकर्तुं संवर्धयितुं च सततं प्रयत्नः विधेयः। मम प्रियाः देशवासिनः, देशस्य अनेकेषु क्षेत्रेषु बांस इति वंशेभ्यः नैकानि सुन्दराणि उपयोगयोग्यानि च वस्तूनि विनिर्मितानि भवन्ति। विशेषतया आदिवासी क्षेत्रेषु वेणोः कुशलाः कर्मकराः कलाकाराः च सन्ति। यदा आरभ्य देशः वेणुसम्बद्धविधिं परिवर्तितवान्, यः आङ्ग्लसमयाद् आरभ्य परिवर्तते स्म, तदा आरभ्य काचित् महती विपणिः सिद्धा जाता। महाराष्ट्रस्य पालघर सदृश क्षेत्रेषु अपि आदिवासी समाजस्य जनाः वेत्रैः सुन्दराणि उत्पादनानि विनिर्मान्ति। वेत्रैः निर्मीयमाणाः पेटिकाः, चायशोधिन्यः, कण्डोलाः, आधानिकाः चेत्यादृशीनि वस्तूनि अत्यन्तं लोकप्रियाणि जायमानानि सन्ति। न केवलम् एतावदेव, अपि तु वेत्रतृणैः अत्यन्तं सुन्दराणि वस्त्राणि, अलङ्कारयोग्य वस्तूनि चापि विनिर्मीयन्ते। अनेन आदिवासी महिलाभ्यः उद्योगावसरः अपि प्राप्यते, तासां च प्रतिभायाः अभिज्ञानमपि जायते। सखायाः कर्णाटकस्य अन्यतमौ दम्पती पूगतन्तुभिः निर्मितान् अनेकान् उत्पादान् अन्ताराष्ट्रिय विपणिषु प्रापयतः। कर्णाटकस्य शिवमोगा जनपदस्य एतौ दम्पती स्तः श्रीमान् सुरेशः, तस्य पत्नी च श्रीमती मैथिली। एतौ पूगतन्तुभिः पट्टपात्राधार हस्तस्यूतादीनि अनेकानि आलङ्कारिकाणि वस्तूनि निर्माताः। एतैः तन्तुभिः निर्मिताः चप्पल इति पादत्रादयः अपि अद्यत्वे जनेभ्यः बहु रोचन्ते। अद्यत्वे अनयोः उत्पादाः लण्डन् नगरे, यूरोपस्य च अन्यासु विपणिषु अपि विक्रीयन्ते। एषः एव अस्माकं प्राकृतिक संसाधनानां पारम्परिक कौशलस्य च विशेषता अस्ति, यानां सर्वेभ्यः रोचते। भारतस्य अस्मिन् पारम्परिके ज्ञाने अशेष विश्वं स्थायी भविष्यस्य मार्गान् पश्यति। अस्माभिः स्वयमपि अस्यां दिशि अधिकाधिकं जागरूकैः भाव्यम्। अस्माभिः स्वयमपि एतादृशानां स्वदेशीयानां स्थानीयानां च उत्पादानाम् उपयोगः करणीयः। अन्येभ्यः अपि उपहाररूपेण एते दातव्याः।
एतेन अस्माकं परिचयः अपि सुदृढः भविष्यति, स्थानीया अर्थव्यवस्था अपि सुदृढा भविष्यति, जनानाम् अधिसंख्यं च उज्ज्वल भविष्यकं भविता। मम प्रियाः देशवासिनः, अधुना वयं शनैः शनैः मन की बात इत्यस्य 100तमम् अभूतपूर्वम् उपाख्यानं प्रति गच्छामः। मया बहूनां देशवासिनां पत्राणि प्राप्तानि, येषु 100तमस्य उपाख्यानस्य विषये तेषां महती जिज्ञासा प्रकटिता अस्ति। 100तमे उपाख्याने अस्माभिः किम् अभिभाषणीयम्, कथम् एतच्च विशिष्टं स्यात् इति कृत्वा भवन्तः यदि मह्यं स्वीयान् परामर्शान् प्रेषयन्ति चेत् तत् मह्यम् अतितरां रोचिष्यते। अग्रिमे क्रमे वयम् आगामिनि अर्थात् 23-द्विसहस्रतमे ईस्वीये वर्षे मेलिष्यामः। तदर्थं भवद्भ्यः सर्वेभ्यः शुभकामनाः। अयं वत्सरः अपि देशस्य कृते विशेषः भवेत्। देशः अभिनवाम् ऊर्ध्वतां च सततं स्पृशन् स्यात्। मिलित्वा अस्माभिः सङ्कल्पः अपि करणीयः, स चापि साकारीकर्तव्यः। अस्मिन् समये बहवः जनाः अवकाशदिनानां मनोदशायाम् अपि भवन्ति। भवन्तः एतेषां पर्वणाम् उत्सवानां च आनन्दाधिक्यम् अनुभवन्तु, परं च किञ्चित् सावधानाः अपि भवन्तु। भवन्तः अपि पश्यन्ति यत् विश्वस्य अनेकेषु देशेषु कोरोना रोगः वर्धमानः अस्ति। अतः अस्माभिः मुखावरण हस्तप्रक्षालनादीनां सावधानतानाम् अधिकतया पालनं कर्तव्यम्। वयं सावधानाः स्थास्यामः चेत् सुरक्षितः अपि स्थास्यामः, तथा च अस्माकम् उल्लासे न काचिदपि बाधा भविष्यति। अमुना सहैव भवद्भ्यः सर्वेभ्यः पुनरेकवारं भूयस्यः शुभकामनाः। भूयो भूयः धन्यवादाः। नमस्कारः।